ॐ ॐ नमो भगवते वासुदेवाय। ॐ गङ्गणपतये नमः। श्रीदुर्गायै नमः। ॐ नमो देव्यै महादेव्यै शिवायै सततं नमः। नमः प्रकृत्यै भद्रायै नियतः प्रणता या देवी सर्वभूतेषु मातृरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। दुर्गायै दुर्गपारायै सारायै सर्वकारुण्यै ख्यात्यै तथैव कृष्णायै धूम्रायै तं नमः। ॐ श्री दुर्गायै नमः। ॐ श्री भगवती राजराजेश्वरी पराम्बिकायै नमः। ॐ सर्वे वै देवा देवीमुपतस्थुः कासित्वं महादेवीति सा ब्रवीत् अहं ब्रह्मस्वरूपिणी मत्तः प्रकृतिपुरुषात्मकं जगत् शून्यं च अहमानन्दानानन्दौ अहं विज्ञानाविज्ञाने अहं ब्रह्मा ब्रह्मणि वेदितव्ये अहं पञ्चभूतान्यपञ्चभूतानि अहमखिलं जगत् वेदोऽहमवेदोऽहं विद्याहमविद्याहम् अजाहमनजाहम् अधश्चोर्ध्वं च तिर्यक्चाहम् अहं रुद्रेभिर्वसुभिश्चरामि अहमादित्यैरुतविश्वदेवैः अहं मित्रावृणावुभौ बिभर्मि अहमिन्द्राग्नि अहमश्विनावुभौ अहं सोमं त्वष्टारं पूषणं भगं ददामि अहं विष्णुमुरुक्रमं ब्रह्माणमुत प्रजापतिं ददामि अहं ददामि द्रविणं हविष्मदे सुप्राप्ये यजमानाय सन्वते अहं राष्ट्रे सङ्गमनि वसुनां चिकित्सि प्रथमा यज्ञियानाम् अहं शुभे पितरमस्य मूर्धन्मम योनिरप्स्वन्तः समुद्रे य एवं वेद स देवीं सम्पदमाप्नोति ते देवा अब्रुवन् नमो देव्यै महादेव्यै शिवायै सततं नमः। नमः प्रकृत्यै भद्रायै नियताः प्रणतास्मताम् तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टाम् दुर्गां देवीं शरणं प्रपद्यामहेश्वरान्नासयित्यै ते नमः। देवीं वाचमजनयन्त देवास्तां विश्वरूपः पशवो वदन्ति सा नो मन्द्रे समृजं दुहानादेनुर्वागस्मानुपशुष्टुतैतु कालरात्रिं ब्रह्मस्तूतां वैष्णवीं स्कन्दमातरं सरस्वतीमदितिं दक्ष दुहितरं नमामः पावनां शिवां महालक्ष्म्यै च विद्महे सर्वशक्त्यै च धीमहि।